ॐ श्रीपार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शङ्करं ब्रह्माण्डाखिलनाथस्त्वं षष्ठीसंहारकारकः त्वमेव पूज्यसे लोके ब्रह्मा विष्णुसुरादिभिः नित्यं पठसि देवेशं कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शङ्कर तत्प्राणेश महाप्राज्ञ संशयं चिन्ति शङ्कर। श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरानने स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात्तस्मात् यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं धनरत्नौघमाणिक्यं तुरङ्गमग्जादिकं ददाति स्मरणादेव महामोक्षप्रदायकं तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये। योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दनः संसारसागरोत्तारकारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालं रूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्माणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरेचिका तया सार्थवचः कृत्वा ततो जातो महीतले संसारसारसर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेदं चिन्तयामि सनातनं गौरतेजो विनायस्तु श्यामतेजसमर्चयेत् जपेत्वाध्यायते पापी स भवेत् पातकी शिवे स ब्रह्मासुरापि च स्वर्णस्ते च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान् महेश्वरी तस्माज्ज्योतिर्भुद्वेदा राधा माधवरूपकं तस्मादिदं महादेवी गोपालेनैव भासितं दुर्वाससो मुनिर्मोहे कार्तिक्यं रासमण्डले ततः पृष्टवती राधा सन्देहं वेदमात्मनः निरञ्जनात् समुत्पन्नं मायातीतं जगन्मयी श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वे विरला वैष्णवास्तथा कलो जानन्ति देवेशी गोपनीयं प्रयत्नतः शठाय कृपणार्थाय दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्मात् यत्नेन गोपयेत्। ॐ अस्य श्रीगोपालसहस्रनाम स्तोत्र महामन्त्रस्य श्रीनारदऋषिः अनुष्टुप् छन्दः श्रीगोपालो देवता कामो बीजं मायाशक्तिः चन्द्रः कीलकं श्रीकृष्णचन्द्रभक्तिजन्य फलप्राप्तये श्रीगोपालसहस्रनाम स्तोत्र जपे विनियोगः। कस्तूरी तिलकं ललाटपटले
वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दिवर्कान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्गाव्रतं गोविन्दं कलवेणुवादनपरं दिव्यङ्गभूषं भजे। अतः स्तोत्रम् ॐ क्लीं देव कामदेव कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगत्पर्ता जगत्पशु मत्स्यो भीमकुहभर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वज गोकुलेन्द्रो महाचन्द्र शर्वरीप्रियकारक कमलामुखलोलाक्ष पुण्डरीकशुभावः दुर्वासा कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोप्तिर्गोत्र कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुज गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकार कृपाकार कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दमर्दनः सहस्राक्ष पुरीभेता महामारीविनाशनः शिव शिवतमोभेता बलरातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपति श्रीनिधि श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी राम श्रियपति शर्वर सर्वरी सर्व सर्वत्र शुभदायक राधा राधितौ राधि राधा चित्प्रमोदक राधा रति सुखोपेतो राधा मोहन तत्पर राधा वशीकरो राधा हृदयम्भोज षट्पद राधा लिङ्गन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृन्दापतिः कोशनिधिः कोकशोक विनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डको दण्डभञ्जनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामोजितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भाव काश्यपिः करुणानिधि कोलाहलो हलिहाली हेली हलधर प्रिय राधा मुखाब्ज मार्तण्डो भास्करो रविजो विदु विधिर्विधाता वरुणो वारुणो वारुणी प्रिय रोहिणी हृदयानन्दी वासुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्दो बधूमल नागो नवाम्बो विरुदो वीरहा वरदो बली
गोपथो विजयी विद्वान् शिपिविष्ट सनातनः परशुराम वचोग्राही वरग्राही शृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधिविघातकः द्वारकावास तत्त्वज्ञो हुताशन्वरप्रदः यमुना वेगसंहारी नीलाम्बरधरः प्रभु विभुः सरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामिनी भूतो वामनो वामनारूह यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उल्लूखली महामानी दामवृत्तो महिषमी भक्तानुकारी भगवान् केशवो जलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अगासुरविनाशी च पूतनामोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कंदर्पकोटिलावण्य चन्द्रकोटिसुशीतल रविकोटिप्रतिकाशो वायुकोटिमहाबल ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमलो कमलाक्षश्च कमलामुकुलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभग्याधिकचितोऽयं महामायी महत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदुष्यंसनहारी साकेतपूर्वासनः चन्द्रावलीपतिः कूल केशिकंसवधूमरः माधवो मधुहा माधवी माधवी को माधवो मधु मुञ्जाटवी गाहमानो धेनुकारिर्धरात्मज वंशीवटविहारी च गोवर्धनवनाश्रय तथा तालवनो देशी भाण्डिर्वनशङ्कः तृणाव्रतकथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्ज मधुव्रत गोपीरञ्जन देवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुह कामः कामरी भक्तोऽयं पुराणपुरुषः कवि नारदो देवलो भीमो बालो बालमुखाम्बुज अम्बुजो ब्रह्मसाक्षी च योगी तत्वरो मुनिः ऋषिभः पर्वतो ग्रामो नन्दीपवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मावृद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्ष क्रोडीकृतजगत्त्रय यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभोधुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च कश्यपस्य वरप्रदः शङ्खचूडपदोद्धामी गोपीरक्षन् तत्परः पाञ्चजन्य करो रामी त्रिरामी वनजो जय फाल्गुनः फाल्गुनसखा विराधवधकारकः रुक्मणी प्राणनाथश्च सत्यभामा प्रियङ्कर कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभु महाधनो महावीरो वनमाला विभूषण तुलसीदां सौभाढ्यो जालन्धरविनाशनः शूरः सूर्यो मृतण्डश्च भास्करो विश्वपूजितः रविस्तमोहावहनिश्च वाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रज गोपीनाथो महिनाथो वृन्दानाथो वरोधकः
प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा ताप्ती गण्डकी सरयूस्तथा राजस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचन शुद्धामयो मृतमयो योगिनो वल्लभ शिव बुद्धो बुद्धिं तापश्रेष्ठो विष्णुर्जिष्णु शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बालो बालवलाहक शिवो रुद्रो नलो नीलो लाङ्गुली लाङ्गुलाश्रय पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपिः काल काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजक्षयकारकः कोमलो वारुणो राजा जलजो जलधारक हारक सर्वपापघ्नः परमेष्टि पितामह खड्गधारी कृपाकारी राधारमण सुन्दर द्वादशारण्यसम्भोगी शेषनागफणालयः कामः श्यामः सुखश्रीद श्रीपतिः श्रीनिधिकृति हरिर्हरो नरो नारो नरोत्तम इषुप्रिय गोपाली चित्हर्ता च कर्ता संसारतारक आदिदेवो महादेवो गौरीगुरुर्नाश्रय साधुर्माधुर्विधुर्धाता त्राता क्रूरपरायण रोलम्बी च हयग्रीवो वानरारिर्वनाश्रय वनं वनि वनाध्यक्षो महावन्द्यो महामुनि श्रीमन्तकमनी प्राज्ञो विज्ञो विघ्नविघातक गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रिय वर्धन्यो वर्धनो वर्धि वर्धिष्णु सुमुख प्रिय वर्धितो वृद्धिको वृद्धो वृन्दारक जनप्रिय गोपाल रमणी भर्ता साम्बकुष्ठ विनाशक रुक्मणी हरण प्रेम प्रेमी चन्द्रावलीपति श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारक स्वश्रेयसशिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानाम् उद्धारकर्षणं कृष्णः कमलपत्राक्ष कृष्णः कमललोचन कृष्णकामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाखी वटः पीपलकः कृति मलिच्छा कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दन हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महो भानुर्वीरबाहुर्महोदधिः समुद्रोब्धिर्कुपारः पारावार सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा राम कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कमलाश्वतरो रामो रामायणप्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भावी भयापः पार्वती भाग्यसहितो भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचन मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादि यमनो यामी यामविधायकः पंसुली पांसुली पासुः पाण्डुर्अर्जुनवल्लभः ललिता चन्द्रकामाला माली मालाम्बुजाश्रय अम्बुजक्षो महायक्षो दक्षचिन्तामणिः प्रभु
मनिर्दिन मनिश्चैव केदारो वद्रिश्रय बद्रीवन् सम्प्रीतो व्यासः सत्यवतीसुतः अम्रारी निहन्ता च सुधासिन्धुर्विदुदय चन्द्रो रविः शिवशूली चक्री चैव गदाधर श्रीकर्ता श्रीपतिः श्रीद श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्ष पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुणध्वज नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेदविद्योदयानिधि भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः शनावणिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिव संकर्षणः शम्भुर्भूतनाथो दिवसपतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुद्रवः निर्वाणनायको नित्यो नीलजीभूतसन्निभः कलाक्षयश्च सर्वज्ञ कमलारूपतत्परः ऋषिकेशः पीतवासा वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभु पुराणपुरुषश्रेष्ठ शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शारङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणाव्रतान्तको भीम साहसो बहुविक्रमः सक्टासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारिनरकेसरी पितामहो गुरुर्साक्षात् प्रत्यगात्मा सदाशिवः अप्रमेय प्रभुप्राज्ञो प्रतर्क्य स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरु अन्तर्यामीश्वरो दिव्यो देवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवाल्लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षु पुण्यचारित्रकीर्तनः कोटिमन्मत्सौन्दर्यो जगन्मोहन विग्रह मन्दस्मिताननो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनश्च चाणूरान्ध्रनिषूदनः इन्दिवरदलश्यामो बर्हिबर्हावतंसकः मुरलीनीनदाह्लादो दिव्यमाल्याम्बराश्रयः सुकपोलयुगः शुभ्रो युगलः शूललाटकः कम्बो ग्रीवो विशालाक्षो लक्ष्मीवच्छुभलक्षणः पीनवक्षश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीरञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्द पूर्णचन्द्रनिभाननः समस्तजगदानन्द सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदत्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामः तारको मूलकारणं षष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियोदित्य भीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः
पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमण सत्यभामा जाम्बवती प्रिय मित्रविन्दानाग्नजेति लक्ष्मणासमुपासितः सुधाकरकुले जातो अनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीषु भोगे मोक्षैकदायकः वेदान्तवेद्यसंवेदो वेदो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञ सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामोदरोन्धरः महानुभाव कैवल्य दायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विक विग्रह असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञ सच्चिदानंद विग्रह विश्वक्सेनः सत्यसन्ध्यः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसङ्गः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीबाणरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभव भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोष सुद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्य कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यनन्दन सारथी नारसिंहो महावीर स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावर्जो वामनो बलिवन्दनः गजेन्द्रवर्धः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वेनतेयर्थो जयी अव्याहतबलेश्वर्य सम्पन्नपूर्णमानस योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायक योगीरथपङ्कजवासो योगमाया समन्वितः नाथबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राण साक्षी चेत प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पण गोचरः तत्त्वत्रयात्मको व्यक्त कुण्डली समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञ शान्तोदान्तो गतक्लमः श्रीनिवास सदानन्दो विश्वमूर्ति महाप्रभु सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्त भुवनाधार समस्त प्राणरक्षक समस्त सर्वभावज्ञो गोपिका प्राणवल्लभ नित्योत्सवो नित्यसौख्यो नित्यश्री नित्यमंगल व्यूहार्चितो जगन्नाथ श्रीवैकुण्ठपुराधिप पूर्णानन्दघनीभूतो गोपवेशधरो हरि कलाप कुसुम श्याम कोमल शांत विग्रह गोपांगनाव्रतो नंतो वृंदावन क्षमाश्रय वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडा समासक्तो नवनीतस्य तस्कर गोपाल कामिनी जारस चोरजार शिखामणि परम ज्योतिः पराकाश परावास परिस्फुट अष्टादक्षासरो मंत्रो व्यापको लोकपावन सप्तकोटि महामंत्र शेखरो देवशेखर विज्ञानं ज्ञानसन्धानस तेजोराशिर्जगत्पतिः भक्तलोकप्रशनात्मा भक्तमन्दार विग्रह भक्तदारिद्र्यमनो भक्तानां प्रीतिदायकः भक्तादीनमनः पूज्यो भक्तलोक शिवशंकर भक्ताभीष्टप्रदः सर्व भक्तागोगनिक्रन्दन अपार करुणा सिन्धुर भगवान भक्त तत्पर
इति श्री सम्मोहन तंत्रे पार्वती ईश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम संपूर्णम।